श्री स्वामी समर्थ. गणपती अथर्वशीर्ष मंत्र. वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा. शांती मंत्र. ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अंगतुष्टवासाः तनुभिः वैशं देवैतं यदायु. ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु. ओम शांति शांति शांति. मूलमंत्र. ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि. तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्. अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता. ओम गणपतये नमः. ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतं आविर्भूतं च सृष्टियादि प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः. नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु
लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अंगतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूल मंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता। ओम गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादि प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः
नमो रातपे नमो गणपते नमः परमपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष धान्मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांती मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्ये अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूलमंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता। ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं
रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्यमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूल मंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता। ओम गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं
रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांती मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अंगतुष्टवासाः तनुभिः वैशं देवैतं यदाय। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूल मंत्र ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं तो तिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता। ओम गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।
एकदन्तं चतुर्हस्तं पाशं कुशं धारणीं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांती मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गपृष्ठवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूलमंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता। ओम गणपतये नमः। ओम एकदन्ताय विद्महे
वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणीं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष ध्यानमंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्यमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूलमंत्र। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता। ओम गण
गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणीं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री
छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणीं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतं आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः
शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अचूर्तम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र न ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायि नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं
बिन्दुरुतरूपं नादः सन्धानं सहिता सन्धिहा शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणीं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं
गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिहा शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणीं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूल मंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः
अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिहा शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अचूर्तम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष धन्वंतर। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र न ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं
तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिहा शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अचूर्तम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष ध्यानमंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वेशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बहुस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं
गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादि प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ गणपती अथर्वशीर्ष मंत्र वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अंगतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूल मंत्र ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं
तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरुतरूपं नादः सन्धानं सहिता सन्धिहा शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतं आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदितं तत्तो जायते सर्वजगदितं त्वतिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं
त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्यमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूलमंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः
त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अचूर्तम् आविर्भूतं च सृष्टियादि प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदाय। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पतिः ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि
त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतं आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष धन्वंतर। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ओम शांति शांति शांति। मूलमंत्र न ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं त्वतिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति
तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवार्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अचूर्तम् आविर्भूतं च सृष्टियादि प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्ये अङ्गुष्ठवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बहुस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्तो जायते सर्वजगदिदं ततिष्ठति
सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शौषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मशक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपतये नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। गणपती अथर्वशीर्ष मंत्र। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम देवाः भद्रपश्चिमार्वे जत्राः स्थैर्य अङ्गतुष्टवासाः तनुभिः वैशं देवैतं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बृहस्पति ददातु। ॐ शान्तिः शान्तिः शान्तिः। मूलमन्त्र ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि। तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम्। अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयसत्त्वं चिन्मयः त्वं ब्रह्मानन्दमयसत्त्वब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि।
सर्वजगदिदं ततो जायते सर्वजगदिदं ततिष्ठति सर्वजगदिदं त्वयि लयमेषयति सर्वजगदिदं त्वयि प्रत्योति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं भैर्भुवस्वरं गणादिपुरमूर्च्छानिं वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनिदुल्सितं तारणं श्रद्धम् एतत्त्वम् अनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता सन्धिः शोषः गणेशविद्याः गणकः ऋषिः निचूर्तगायत्री छन्दः गणपति देवता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणं मुषक्ध्वजं रक्तं लम्बोदरं शूर्पकर्णकं वाससनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियादे प्रकृतिः पुरुषात् पर एव ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपये नमो गणपते नमः परमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। फलश्रुति अथर्व शीर्ष्यादित् स ब्रह्मभूय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नर्बाधयते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुज्यानो अपापो भवति सर्वत्राधियानो पापविघ्नो भवति धर्मार्थकाममोक्षं च वन्दति इदम् अथर्वशीर्षं शिष्यान् देहं यो यदि मातस्यति स पापीयान् भवीत् सहस्रवर्तनात् यं कामं धीते तं तमेन साधयेत् अनन्यगणपतिमेविष्याचित्तवाग्मयी भवेत् चतुर्थामनश्रन जपति स विद्यावान् भवति इत्यार्थवर्णवाक्यं ब्रह्मायावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वां कुर्यार्जितं स वैश्रवणोपमो भवति यो लार्जर्जिति स यशवान् भवति स मेधावान् भवति यो मोदकं सहस्रेण यजति स वच्यति फलप्राप्नोति यं
हा साज्य समिद्वि भर्जयति स सर्वलभते स सर्वलभते। अष्टो ब्रह्मणभ्य सम्यग्राह्या हि त्वां सूर्यवर्चस्वी भवेत्। सूर्यग्रहे महानद्यां प्रतिमासा निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविद्यात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वं विद्भवति स सर्वविद्भवति। यः एवम् इदम् इत्युपनिषदः शान्तिमन्त्र। ॐ भद्रं कर्णिभिः शृणुयाम देवाः भद्रं पश्यमार्भिर्जत्राः स्थैर्याङ्गतुष्टवासाः तनूभिः वैशं देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषः विश्ववेदाः स्वस्ति नक्षत्र अरिष्टनेमिः स्वस्ति न बहुस्वतेर्ददातु। ॐ सहनावन्तु सहनो न भुक्तु सह वीर्या कुर्वावहै तेजस्विनावधीतम् अस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री स्वामी समर्थ।